गणेशाय नमः। नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावाचं सैत्यम् आयु कामादिसिद्धये प्रथमं वक्रतुण्डं च एकदण्डं पुतीयकं पुतीयं कृष्णपिङ्गश गजवक्त्रचतुरकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च षष्ठं किमवाजीर्णं दूरवन्दं तटास्तनं नवमं चूर्णं च दशेतु विनायकम् एकादशन्त गणपति द्वादशेता गजाननं द्वादशेताति नामानि प्रसेन्दय पटेन जपिनिन्नाभयतस्य सर्वसिद्धे करे प्रभु। विद्याति लवति विद्या धनाति लवते धनं पुत्राति लवति पुत्रं मोक्षाति लवति गतिं जपे गणपति स्तोत्रं सर्वे वाचं सर्वत्रे सर्वत्रे सिद्धि च नवते लत संशयः अष्टमीमादिनेवे च निखित्वा समर्पय तस्य विद्या भवे सर्वा गणेशात् साधता। एतर्षि नारदपुराणे शङ्करनाथ गणपति स्तोत्रं सम्पूर्णम्।